चीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिग्मो जिष्टनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय खामन्नमिघवः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जयखाम्बादयवः तेभ्यो दश प्राचीर दश दक्षिण दश प्रतीचीर दशोद्दीचीर दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिग्मो जिष्टनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय खामन्नमिघवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोर्धीचीर दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिग्मो जिष्टनो द्वेष्टितमेघाञ्जं मे दद्मः हरिः ॐ मा ॐ स्व ॐ भुव ॐ भू ओम हरिः ओम भयगुं सोम व्रते तव मनस्तनो कुविव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रश्राम्बिकया तञ्जुखुस्वाहैकते रुद्रभाग आगुस्ते पशुः अवरुद्रमदीमस्यपदे वन्त्र्यम्बकं जथानो पश्य संस्करद्यथानः श्रेयसंस्करद्यथानो व्यवसाययातो वेगजमसि वेगजङ्गमे स्वाय पुरुखाय वेगजं मा सुखं मेघाय मैक्यैत्रम्बकं यजामहि सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातो त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुदः एतदेरुद्रावसं तेन परो मूजवतोतीः अवददन्वा पिनागावसः कृतिवासा ऐगुंसन्नः शिवोतीः त्र्यायुखञ्जवदग्नेः कश्यपशद्रायुखं मा जतेवेगुत्र्यायुखं तन्नोऽस्तु त्र्यायुखं मा शिवो नामा शिश्वतिते पिता नमस्तेऽस्तु मा हिग्गुंसेः निवर्तयाम्यायुखेनाद्याय प्रजनना यराय स्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ ॐ हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सा